पुत्राय गी मम गवासिनि द्वां त्रिशंशरूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकलारिणे वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलं य वन्द्याय पाशाम्बुषधराय च श्रीमदे गजकन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय बालाय हैरम्बाय महात्मने निकडाय खुवाहा कृष्णशृङ्गाय याचिताय क्षिप्राविष्टा कदायिनि सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्बि यज्ञसोदाय सर्वविघ्ननिवारिणि दुर्वादरसुपूज्याय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलम् सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशाय मङ्गळं विघ्नहर्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखायै कदन्दाय श्रीगणेशाय मङ्गलं समस्तगणनाथाय विष्णुवेदूमघे ददे त्रयक्षाय फलच्चन्द्राय श्रीगणेशाय मङ्गलम् चतुर्षीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय कूजाय श्रीगणेशाय मङ्गलं तुण्डिनि कपिलाख्याय श्रेष्ठाय ऋणहरिणि उद्दण्ठरूपाय श्रीगणेशाय मङ्गलं कष्टाहर्ते द्विदेहाय भक्तेष्टजयदायिनि विनायकाय विभवे श्रीगणेशाय मङ्गलम् सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलं श्रीचामुण्डा सुपुत्राय प्रसन्नवत् कण्ठप्रेमपुत्राय गही मम द्वां त्रिशं रूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकिणि वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वापहारिणे गचानराय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाम्बुषधराय च श्रीमदेगजगन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय बालाय हैरं महात्मने कडाय गुवाहाय श्रीगणेशाय मङ्गलं पृष्णशृङ्गाय याचिताय क्षिप्राविष्टा तदायिने सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गळम् विलम्बियज्ञसोदाय सर्वविघ्निवारिणे दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्री श्रीगणेशाय मङ्गलं सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्री घ्नघे दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदम्बाय श्रीगणेशाय मङ्गलं समस्तगणनाथाय विष्णुवेदूमगे ददे त्रयक्षाय फल चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने मतुण्डाय कूजाय श्रीगणेशाय मङ्गलं तुण्डिने कपिलाख्याय श्रेष्ठाय ऋण हरिणी उद्धण्ठण्ठरूपाय श्रीगणेशाय मङ्गळं कष्टाहर्ते द्विदेहाय भक्तेष्ट जयदायिनी विनायकाय विभवे श्रीगणेशाय मङ्गलं सच्चिदानन्दरूपाय दुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गळं श्रीचा पुत्राय प्रसन्नवन्दनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलम् श्रीराजराजसेव्याय श्री राजा राजा कण्ठप्रेमपुत्राय गवी मम गवासिनि द्वां त्रिशंशरूपयुक्ताय श्रीगणेशाय मङ्गलम् आदिपूज्याय देवाय दन्तमोदकदा वल्लभप्राणकान्दाय श्रीगणेशाय मङ्गलं लम्बोधराय चान्दाय चन्द्रगर्वापहारिणे गजाननाय प्रभवे श्रीगणेशाय मङ्गलम् पञ्चहस्ताय वन्द्याय पाशाम्बुषधराय च श्रीमदे गजगन्माय श्रीगणेशाय मङ्गलं द्वैमातुराय मातुराय बालाय हैरं महा डाय गुवाहाय श्रीगणेशाय मङ्गलं कृष्णशृङ्गाय याचिताय क्षिप्राविष्टा तदायिनी सिद्धिबुद्धिप्रमोदाय श्रीगणेशाय मङ्गलं विलम्ब्य दाय सर्वविघ्ननिवारिणे दुर्वादलसुपूजाय श्रीगणेशाय मङ्गलं महाकाय भीमाय महासेनाग्रजन्मने त्रिपुरारिवारोधगात्रे श्रीश्रीगणेशाय मङ्गलं सिन्दूरारम्यवर्णाय नागबन्धोदराय च आमोदाय प्रमोदाय श्रीगणेशायमम् घ्नहत्ते दुर्मुखाय विघ्नहर्त्रे शिवात्मने सुमुखाय कदन्दाय श्रीगणेशाय मङ्गळं समस्तगणनाथाय विष्णुवेदूमगे त्रयक्षाय फल चन्द्राय श्रीगणेशाय मङ्गलं चतुर्शीयाय मान्याय सर्वविद्याप्रदायिने वक्ततुण्डाय कूजाय श्रीगणेशाय मङ्गलम् तुण्डिने कपिलाख्याय श्रेष्ठाय ऋणहरिणि उद्धण्ठण्ठरूपाय श्रीगणेशाय मंगलं कष्टाहर्ते द्विदेहाय भक्तिष्ठ जयदायिनि विनायकाय विभवे श्रीगणे य मङ्गलं सच्चिदानन्दरूपाय निर्गुणाय गुणात्मने वाडवे लोकगुरवे श्रीगणेशाय मङ्गलम् श्रीचामुण्डा सुपुत्राय प्रसन्नवर्धनाय च श्रीराजराजसेव्याय श्रीगणेशाय मङ्गलं श्रीराजराजसेव्याय श्रीगणेशाय